अयि संस्कृत प्रेमिणः श्रोतारः, संस्कृत साप्ताहिकीति कार्यक्रमे भवतां समेषां हार्दिकं स्वागतम्, अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अङ्कम् आदाय पुनरेकदा उपस्थितोऽस्मि अहं दिव्यानन्द झा। प्रियाः श्रोतारः, सर्वादौ शृणुमस्तावत् सुभाषितमेकम्, तच्च सुमधुरस्वरेण प्रस्तौति मम सहयोगी रूपलाल शर्मा। यस्य कृत्यं न विघ्नन्ति शीतमुष्णं भयं रतिः, समृद्धिरसमृद्धिर्वा स वै पंडित उच्यते। अर्थात जिसका कार्य कभी सर्दी, गर्मी, भय, प्रेम, समृद्धि अथवा अभाव से बाधित नहीं होता, वही वास्तव में श्रेष्ठ है। अहो साधु कथितं पंडितानां विषये। मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र अद्य मातुः लक्ष्म्याः भावपूर्णं स्तवनं विदधाति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गने वमुकुला भरणं तमालम् अंगीकृताखिल विभू तिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल देवताया। मुग्धा मुहुर्विदधति वदने मुरारे, प्रेमत्रपा प्रणिहिता निगता गतानि। मालादृशोर्मधुकरीव महोत्पलेया, सा मे श्रियं दिशतु सागर संभवाया। अद्भुतं खलु श्रीमत् शंकराचार्य विरचितं कनकधारा स्तोत्रम्। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। त्रिपुरा नागालैंड प्रदेशयोः भारतीय जनता पार्टी इति दलस्य संयुति प्रशासनं यथावत् प्रचलति। प्रधानमन्त्रिणा नरेन्द्र मोदिना सहयोगाय दलीय कार्यकर्तृभ्यः धन्यवादः ज्ञापितः। प्रधानमन्त्रिणा नरेन्द्र मोदिना नवदिल्ल्याम् 8मः रायसीना संवादः समुद्घाटितः। G20 देशानां विदेशमन्त्रिभिः ऋतु परिवर्तन, आतंकवाद, मादक पदार्थानां च प्रयोगे नियन्त्रणाय अन्ताराष्ट्रिय सहयोग सुदृढीकरणे समाह्वानं कृतम्। विधिमन्त्रिणा किरेन रिजिजुना प्रोक्तं यत् न्यायपालिका प्रशासनं च सम्भूय बाल यौन शोषण समस्यां समासाधयितव्या। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया भोपाले 7मं अन्ताराष्ट्रिय धम्म सम्मेलनं समुद्घाटितम्। प्रधानमन्त्रिणा त्रिपुरा जनैः भाजपा दलस्य पक्षे मतदानाय धन्यवादः अभिव्यक्तः। श्रुताः अस्माभिः साप्ताहिक्याः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते नवदिल्लीस्थे श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये सहायकाचार्याः डॉ दिनेश यादव महाभागाः।
सम्प्रति अस्मदीय सहयोगिना सुरेश शर्मणा साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति यादववराणां विचारान्। संस्कृत सूक्ति सौरभेण सुरभिताः ज्ञान गंगा प्लाविताश्च प्रियाः श्रोत्रीवर्याः संस्कृत साप्ताहिक्याः ज्ञान विज्ञान प्रभागे साक्षात्कार संवादाय आकाशवाण्याम् अद्य अस्माभिः सह विराजन्ते नवदेहलीस्थस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य शिक्षापीठे सहायकाचार्याः युव शास्त्रज्ञाः डॉक्टर दिनेश यादव महाभागाः यादववर्याणां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं सुरेश चंद्र शर्मा हार्दिकं स्वागतम् अभिनन्दनं च करोमि। नमो नमः महोदय, भवताम् अपि अत्र हार्दं स्वागतम् अभिनन्दनं च। अन्येषाम् अस्माकं श्रोतॄणां ये संस्कृतं श्रोतुं सिद्धाः भवन्ति तेषां सर्वेषां हार्दम् अभिनन्दनं करोमि। मान्यवर्याः, वर्तमाने संस्कृत भाषायाः लोकोपकारिता कथमस्ति इति विषये भवतां विचाराः। वर्तमाने संस्कृतस्य लोकोपकारिकता विषये यदि वयं चिन्तां कुर्मः चेत् वयं वक्तुं शक्नुमः निर्दुग्धाः गावो घण्टाभिः विक्रेतुं न शक्यन्ते। अस्याः भाषायाः सर्वाङ्गपूर्णं व्याकरणम्, अस्याः भाषायाः अप्रतिम शब्दकोशः, वैज्ञानिकलिपिः, विषय व्यापकता, विपुल साहित्यम् एवं च अस्माकं प्राचीनतम वेदाः पुराणानि एतस्याः भाषायाः मुख्यभूतानि वर्तन्ते। अतः एषा भाषा सर्वदा लोकोपकारी भाषा अस्ति। एवं च वयं वक्तुं शक्नुमः वर्तमाने यदि वयं सुखपूर्वकं जीवनं यापयितुम् इच्छामः चेदेव संस्कृतभाषा आवश्यकी। संस्कृते एव एषः सन्देशः प्रदत्तः वर्तते वसुधैव कुटुम्बकम्। अन्यत्र कुत्रापि नोच्यते, केवलं संस्कृतभाषायामेव लिखितमस्ति। एषः संसारः, अस्माकं परिवारः, अस्माकं कुटुम्बः। संस्कृते एव सर्वासां समस्यानां समाधानं दृश्यते। यदि सुखपूर्वकं गृहे वासं कर्तुम् इच्छामः चेत् वास्तुशास्त्रम् आवश्यकम्। वास्तुशास्त्रम् अस्माकं संस्कृते एव अस्ति। यदि सुखपूर्वकं निरोगजीवनं वयं वाञ्छामः चेत् तस्य मूलाधारः वर्तते अस्माकं योगपद्धतिः। योगशास्त्रमपि संस्कृते एव कथितमस्ति, मूलं तस्य संस्कृते एव अस्ति। इतोपि अस्माकं वैज्ञानिकतथ्यानि यानि इदानीं प्रस्तूयन्ते विभिन्नैः वैज्ञानिकैः, तानि तथ्यानि सहस्राधिकवर्षेभ्यः प्राक् अस्माकं प्राचीनतमग्रन्थेषु लिखितानि वर्तन्ते। अतः विज्ञानविषये अपि पाश्चात्यैः या घोषणा क्रियते अस्माकं ज्ञानमस्ति विज्ञानमिति, तदपेक्षया एतत् सर्वम् अस्माकं शास्त्रेषु निबद्धमस्ति। इतोपि यदि आनन्दानुभूतिः आवश्यकी चेत् संगीतशास्त्रम्, नाट्यशास्त्रम्, साहित्यशास्त्रम् एतदपि सर्वं संस्कृतभाषायामेव अस्ति। यदि वयं भारतीयां संस्कृतिम् अवगन्तुम् इच्छामः, तस्याः परिपालनं कर्तुम् इच्छामः चेद् भारतीये सांस्कृतिकं यद् गौरवमस्ति तदपि संस्कृतभाषायामेव निबद्धमस्ति। वर्तमाने विविधसमस्यानां समाधानाय ज्योतिषशास्त्रमपि अस्माकं सर्वेषां मार्गदर्शनं करोति। अतः संस्कृतं सर्वदा उपयोगी अस्ति। अतः संस्कृतस्य अनुसरणम् अस्माभिः सर्वदा करणीयमेव। मान्यवर्याः, एतस्य संवादप्रभागस्य अन्तिमे अंशे प्रश्नः यत् एषा संस्कृतभाषा पुनः जनभाषा कथं भवितुं शक्नोति
केन प्रकारेण एतदर्थम् अस्माभिः प्रयासाः करणीयाः। प्रायः एषः प्रश्नः जनानां भवत्येव, संस्कृतं पुनः जनभाषा किमर्थमिति। अस्माकं भारतीय संस्कृतेः सभ्यतायाश्च आधारभूतायाः संस्कृतभाषायाः प्रवर्धनेनैव संस्कृतेः सम्यक् परिवर्धनं भवितुमर्हति। अस्माभिः सदैव भारतीय संस्कृतेः संरक्षणाय परिवर्धनाय च भाषेयं बाल्यादेव बालानां व्यवहारे उपयोक्तुं शक्या। तदानीमेव अस्माभिः एतद्विषये चिन्तनीयम्। किञ्च एषा मृतभाषा, पण्डितानां भाषा इति मन्यमानाः वयम् इमां मनःस्थितौ परिवर्तनं समायातुं शक्नुमः। यतः अस्माभिः सदैव व्यवहारे उपयोक्तव्या इयं भाषा। एषा भाषा अस्माकं गुरुगौरव सम्मानिता भाषा अस्ति। एतस्याः विषये अस्माकम् आचार्यैः उक्तमस्ति, यावद् भारतवर्षं स्याद् यावद् विन्ध्य हिमाचलौ यावद् गंगा च गौदा च तावदेव हि संस्कृतम्। तो संस्कृतं तो अचिरम् अस्ति, सर्वदा आसीद्, सर्वदा अस्ति, सर्वदा भविष्यति अपि। मान्यवर्याः, भवद्भिः साकं संवादानन्तरं वयं धन्याः। भवद्विचारैः वयम् अनुरञ्जिताः। पुनरेकवारम् आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः। धन्यवादाः श्रीमन्। अत्र आहूय सर्वेषां पुरतः एनं विषयम् उपस्थापयितुम् अवसरं कल्पितवद्भ्यः भवद्भ्यः आकाशवाणी जनेभ्यः धन्यवादाः। आचार्याणां डॉक्टर दिनेश यादव महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत समाराधकाः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। मार्च मासस्य तृतीये चतुर्थे च दिने काशी हिन्दू विश्वविद्यालयस्य व्याकरण विभागेन अन्ताराष्ट्रियं संस्कृत सम्मेलनम् आयोज्यते। अस्मिन् सम्मेलने विविध शास्त्रदृष्ट्या शाब्दबोध विमर्शः इति विषये विद्वांसः निजविचारान् उपस्थापयन्ति। मध्यप्रदेशस्य उज्जयिन्यां महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयेन बुध गुरुवासरयोः 6th युव महोत्सवः आयोजितः। द्विदिवसीये महोत्सवे विश्वविद्यालय छात्रैः नैकेष् कार्यक्रमेषु भागो भजितः। दिल्ली विश्वविद्यालयस्य संस्कृत विभागेन भारतीय दर्शनानुसन्धान परिषदः संयुक्त तत्वावधाने बुधवासरे एकदिवसीया कार्यशाला आयोजिता। अस्यां कार्यशालायाम् अद्वैत प्रस्थानेषु ज्ञानमीमांसा इति विषये चर्चा सञ्जाता। संस्कृत भारत्याः दिल्ली प्रान्तेन अमृत महोत्सव व्याख्यानमालायां किमर्थं संस्कृतम् इति विषयम् अवलम्ब्य व्याख्यानमेकम् आयोजितम्। गुरुवासरे अन्तर्जाल माध्यमेन आयोजिते कार्यक्रमे श्रीमान् दिनेश कामतः निजविचारान् प्राकटयत्। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य बालमनोवल्लरी प्रभागे मम सहयोगिन्या साधना शर्मणा प्रस्तूयते एका रुचिकरा बालकथा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति काकस्य उपायः। एकः महावृक्षः आसीत्। तत्र एकः काकः पत्न्या सह वसति स्म। तस्यैव वृक्षस्य कोटरे कश्चन कृष्णः सर्पः अपि वसति स्म। यदा काकी प्रसूता भवति तदा कृष्णः सर्पः तस्याः शावकान् खादति स्म। एतेन काकः काकी च महत् दुःखम् अनुभवतः स्म। अतः एकदा काकः स्वमित्रस्य शृगालस्य समीपं गत्वा स्वदुःखं व्यक्तवान्। तदा सः एकम् उपायं सूचितवान्। तदनन्तरं काकः उड्डयनं कुर्वन् नगरम् आगतवान्। तत्र महाराजस्य प्रसादस्य सरोवरे अन्तःपुरस्त्रियः जलक्रीडायां मग्नाः आसन्।
तासां वस्त्राणि आभरणानि च सरोवरस्य सोपानेषु स्थापितानि आसन्। काकः तत्र गतवान् एकं सुवर्णहारं स्वीकृत्य अरण्याभिमुखं प्रस्थितवान्। तद्दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। काकः अरण्यम् आगत्य महावृक्षस्य कोटरे तं हारं पातितवान्। स्वयं च दूरं गतवान्। राजभटाः अत्र आगतवन्तः। कोटरे तत्र हारं दृष्टवन्तः। तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्। राजभटाः दण्डप्रहारेण तं मारितवन्तः, हारं च नीतवन्तः। तदनन्तरं काकः पत्न्या सह सुखेन जीवितवान्। अतएव बालाः कर्म फलदमेव भवति। अशुभस्य अशुभं फलं, शुभस्य च शुभं फलम्। अहो नितरां ज्ञानवर्धनी कथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति कविकुलगुरु कालिदास विषयकानि संस्कृत हिन्दी मगही भाषासु कतिचन वाक्यानि। प्रथमं वाक्यमस्ति महाकवि कालिदासः न केवलं भारतस्य प्रत्युत विश्वस्य श्रेष्ठ कविः अस्ति। पहला वाक्य है महाकवि कालिदास न केवल भारत के अपितु विश्व के श्रेष्ठ कवि हैं। मगही में महाकवि कालिदास न केवल भारत के अपितु विश्व के श्रेष्ठ कवि हल्थिन्। द्वितीयं वाक्यमस्ति महाकवि कालिदासस्य प्रतिभा सर्वतोमुखी अस्ति। दूसरा वाक्य है महाकवि कालिदास की प्रतिभा सर्वतोमुखी है। मगही में महाकवि कालिदास के प्रतिभा सर्वतोमुखी हलै। तृतीयं वाक्यमस्ति संस्कृत साहित्ये अयं महाकविः अद्वितीय स्थानं धारयति। तीसरा वाक्य है संस्कृत साहित्य में महाकवि कालिदास का अद्वितीय स्थान है। मगही में संस्कृत साहित्य में महाकवि कालिदास के अद्वितीय स्थान है। चतुर्थं वाक्यमस्ति महाकविः कालिदासः कविकुलगुरुः इति कथ्यते। चौथा वाक्य है महाकवि कालिदास को कवि कुलगुरु कहा जाता है। मगही में महाकवि कालिदास के कवि कुलगुरु कहल जा है। पंचमं वाक्यमस्ति विश्व साहित्ये कालिदासस्य तुलना शेक्सपियर इत्यनेन सह भवति। पांचवा वाक्य है विश्व साहित्य में कालिदास की तुलना शेक्सपियर के साथ होती है। मगही में विश्व साहित्य में कालिदास के तुलना शेक्सपियर के साथ होव है। धन्यवादाः। संस्कृत हिन्दी भाषाभ्यां सह मगही भाषायाः अयं संगमः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् अन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानाम् उल्लेखो विधीयते। फरवरी मासस्य 27 दिनाङ्के आसीत् स्वातन्त्र्यवीरस्य चन्द्रशेखर आजादस्य हुतात्म दिवसः। मार्च मासस्य 2 दिनाङ्के आसीत् भारत कोकिलेति नाम्ना सुप्रथितायाः सरोजिनी नायडू वर्यायाः स्मृति दिवसः। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृत साप्ताहिकी sanskritsaaptahikie@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्। जयतु संस्कृतम्, जयतु भारतम्।